अद्य सर्वे आनन्दिताः सन्ति, कार्याणि अपि कुर्वन्ति च। आम्, अद्य संस्कृतदिनः अस्ति, अतः सर्वे कार्याणि झटिति कुर्वन्ति। अहम् अद्य संस्कृतदिनस्य कृते भाषणं करोमि। किं त्वं जानासि विश्वसंस्कृतदिनं कदा आचर्यते? अहं जानामि, प्रतिवर्षे श्रावणपूर्णिमायां विश्वसंस्कृतदिनम् आचर्यते। अयं दिवसः प्रथमवारं 1991 तमे वर्षे आचर्यते। अरे, किन्तु संस्कृतभाषायाः विषये किमपि कथयतु। तिष्ठ, अहं कथयामि। संस्कृतभाषा प्रायः 350 वर्षं पुरातना अस्ति। संस्कृतभाषा भारतस्य प्राचीना पवित्रतमा च भाषा अस्ति। देवानां भाषा इति तस्याः ख्यातिः। संस्कृतभाषायाः विषये जागरूकता सम्मानं च प्रसारयितुं विश्वसंस्कृतदिवसः आचर्यते। प्रधानमन्त्री नरेन्द्र मोदी महोदयः संस्कृतभाषायाः लोकप्रियकरणाय प्रचाराय च बलं प्रदत्तवान्। अस्मिन् दिने सम्पूर्णदेशे बहवः कार्यक्रमाः अपि भवन्ति। हे मित्राणि, एतदपि शृणुत। कर्नाटकस्य शिमोगा जनपदे मुत्तूर् नामः ग्रामः अस्ति। तत्र जनाः संस्कृतभाषायाः वदन्ति एव। हे, अहमपि किमपि श्रावयामि। श्रीलङ्कादेशे अपि विश्वसंस्कृतदिनं प्रतिवर्षम् आचर्यते। अस्मिन् वर्षे श्रीलङ्कादेशे अपि कोलम्बो इत्यत्र विश्वसंस्कृतदिनम् आचरिष्यते। बहु उत्तमं। जयतु देवभाषा संस्कृतभाषा।